ऐं भगवद्वाग्वादिने नमः हरिः ॐ। अद्यन्नं प्रजेम विपानां सर्वं अद्यतं प्रणये विपानां पञ्चभूतानि। अद्यन्नं प्रजेम विपानां सर्वं अद्यवारूपं सापो नद अविदं पृथिवीयपुतेयुर्वायु आकाशम्। अद्याम् पूर्णाम् प्रापितम् पूर्णम् वेदान्नम् प्रद्यते वितन्ने सुपश्य सारेन्नावित अना ब्रह्मणाम् सताम् मादेन्नद्यतो ऋतम् वाने प्रदवश्ययामि परिवश्ययामि पृथिवी अप्योजित वायुमाकाशे प्रदेविदन्तम् शुभम् शुभमिते यतात् जन्मेम् विपानः पातते नितम् अति अद्भुतम् अद्भुतम् प्रणे निदानम् स्वयम् भूतानि श्रुते विपानः सर्वं प्रदानः। ॐ शान्ति शान्ति शान्तिः हरिः ॐ।